ष्णाकम् वीर्याणि प्रवाचिम् यत् पार्तिभानि नृभमेर्जाकुंसु य हस्कभाय सदस्तं विचक्रमानरमणे स्वदेक्षयन्ति पवनानि विश्वा परामात्रमे पृथिवीमेष क्षेत्राय विष्णुम् मनसे वीरयोजनासावृच्छति कुंसजनिमेष क्षेत्रस्यन्न दृष्टान्त्रे ह्यस्ततावसि सूर्याचन्द्रमसो धाता पूर्णमकल्पयत् पञ्चान्तरिक्षमदशी वसा पवित्रमसतारं वसा पदभसा पवित्रेण सततारेण बभूव जातवेदस जनावा मसोम मराति यतो निदाहति वेदः सनपरय जदुगानियो वाणी नदुर्गा जातवेदसिन्दम मनावा धृढच्छक्नि अग्ने अत्रव मनसा गृणाना स्नायुं भूद्ध विदाधनुना कृतना जत गङ्घः इंद्र मदीधर ध्रुवं ध्रुवेरिज तस्म देवाज प्रपन्नय ब्रह्म नृति ध्रुवादृथिवी ध्रुवं विश्विधं जगत ध्रुवाव मे ध्रुवा राज मायाम वृजावसी

चन्द्राम् हिरण्मयेम् लक्ष्मीम् जातवेदो ममामः जातवेदो लक्ष्मीमनमगामिने यस्याम् हिरण्यम् इन्द्रेयम् गाम त्वम् पुरुजानस्मिताम् पद्मिनीम् विरणमहम् भ्रमस्ये अलक्ष्मित्यवर्णे तव स्वादजाता वनस्तदस्थवृक्ष

भवसे माता चंद्र जुर्या एकनिधर्मा भान महालक्ष्मी वो पास नहीं है दनम एकनिधर दनम बायर दनम सूर्या दनम भजन दनम इंद्रा ब्रह्मपदिम्बर नंदराम अस्तुंदे

ृये यक्षान्ताय निर्दयेऽर्थिनाम् श्रीमे निवासाय श्रीनिवासाय मङ्गलम् वेदाङ्गेष्ठय श्रीमाम् सहस्रशीरुषा पुरुषः सहस्रागुष्यपूरुषः

क्ष्मस्वृतिस्थ महानग्निश्वाक्षर स्वाग्रभक्तृभंद स्तना